ओम नमः सर्वेभ्यः। मम नाम मनोज जैनः अस्ति। मम अनुक्रमाङ्कः वर्तते पुनः 3 अधिकं 900 903 इति। अहं केन्द्रीयसंस्कृतविश्वविद्यालये राजीवगान्धीपरिसरे शिक्षाशास्त्री द्वितीयवर्षे अस्मि। मम विषयः वर्तते पर्यावरणीयशिक्षान्तर्गते स्वस्य अनुभवः। महोदयेन प्रदत्तं कार्यमस्ति एतत्। पश्यन्तु, प्रकृतेः विषये मम पूर्वस्य अनुभवः के सन्ति, तान् अनुभवान् अद्य अहं भवतां सर्वेषां समीपे वदामि इति। प्रकृतेः विषये मम पूर्वस्य अनुभवः एवं वर्तते। बाल्यकालस्य स्मृतिरूपेण अनुभवः। बाल्यकाले वयं सर्वे प्रकृत्या प्राप्तवृष्टिजले स्नानं कृतवन्तः। वयं सर्वे कृतवन्तः एव। पश्यन्तु, अत्र बालकाः क्रीडन्ति। केऽपि बालकाः अत्र नौकां कृत्वा मनोविनोदं कुर्वन्ति। एवमेव सर्वे कृतवन्तः खलु। तथैव प्रकृत्याः प्राप्तवृष्टिजले स्नानं कृत्वा या अनुभूतिः भवति सा अद्भुता एव वर्तते। तस्याः विषये प्रायः सर्वे जानन्ति एव। भवन्तः सर्वे जानन्ति एव, अत्र संशयः नास्ति इति। सा विषयः केवलम् अनुभूतेः कारणम् एव अस्ति इति। पुनः चिन्तयन्तु, बाल्यकाले सर्वे कर्गदनौकां कृत्वा वृष्टिजले स्थापितवन्तः। भवन्तः सर्वे कृतवन्तः न वा इति? नौकां कृत्वा वृष्टिजले स्थापितवन्तः। वृष्टिजले एतां क्रियां कृत्वा नैसर्गिकरूपेण सर्वेषां हृदये आनन्दं भवति एव। स्वाभाविकम् आनन्दम् एतत्। एतस्य आनन्दस्य सामान्यकारणं किमस्ति? प्रकृतितत्त्वमेव, नाम वृष्टिजलम् एव अत्र सामान्यं कारणं वर्तते। अतः वक्तुं शक्यते सर्वेषां प्रकृत्याः सह निवासम् आन्तरिकम् आनन्दस्य कारणम् अस्ति इति प्रथमः अनुभवः। पुनः पश्यतु, पर्वतानां समीपे अनुभवः। यदा अहं तत्र गतवान् पर्वतसमीपे, तदा तस्मिन् काले मम मनसि के सन्ति अनुभवाः, तान् अनुभवान् भवतां सर्वेषां समीपे प्रकटीकरोमि इति। यदा अहं बालः आसं तस्मिन् समये एकदा गृहस्य समीपे स्थितपर्वतानाम् उपरि एवमेव गतवान्। नाम पर्वतानाम् उपरि गत्वा तथा अहं ग्रामं प्रति दृष्टिं दत्तवान्। एवं कृतवान्। पश्यन्तु, अत्र एषः किं कुर्वन् अस्ति? सः तत्र अधः दृष्टिं ददाति इति। तथैव अहं कृतवान्। तस्मिन् समये पर्वतानाम् उपरि गत्वा तथा अहं ग्रामं प्रति दृष्टिं दत्तवान् इति। तदा ग्रामं परितः शोभनम् अरण्यम् अस्ति इति ज्ञात्वा महा आनन्दम् आगतमासीत्। ग्रामस्य उत्तरभागे एका नदी वर्तते। तस्याः नद्याः नाम वर्तते कुडी इति। नामका एका नदी आसीत्। तां नदीं दृष्ट्वा तथा च तस्याः नद्याः कलकल इति ध्वनिं श्रुत्वा बहु आनन्दम् अनुभवामि स्म। सर्वे जानन्ति एव, यदा ते तत्र उपविशन्ति, नाम गच्छन्ति, तदा के अनुभवाः सन्ति इति। पुनः एतस्य आनन्दस्य प्रमुखकारणं प्रकृतेः दर्शनम् एव अस्ति इति। पुनः एकः वर्तते तीर्थयात्रासमये अरण्यभ्रमणानुभवः इति। भारतस्य झारखण्डप्रान्ते जैनानां विशालतमः वृहत्तमः च तीर्थस्थलः नाम मधुवनः शिखर्जी इत्याख्यः विख्यातः वर्तते। अस्य पर्वतस्थलस्य बहु विस्तारः वर्तते। पश्यन्तु भो, अत्र साक्षात् अस्ति इति। तस्य पर्वतस्य नाम किमस्ति इति चेत् श्री सम्मेद शिखर जी इति वर्तते। पश्यन्तु, अत्र एकः देवालयः वर्तते। अस्य देवालयस्य नाम किमस्ति इति चेत् जलमन्दिरम् इति वर्तते। पश्यतु,
एतस्य मन्दिरस्य नाम एतं परितः किमस्ति, अरण्यमेव वर्तन्ते। पश्यतु, सामान्यनियमः अस्ति एतत्, तत्र गत्वा किमिति, वने अस्मिन् पदभ्याम् एव गन्तव्यमिति सामान्यनियमः अस्ति। यदा अहं तत्र गतवान् तदा तस्मिन् वने बहूनां वन्यजीवानां दर्शनम् अभवत्। अहं दृष्टवान् यत् ये स्वतन्त्ररूपेण यत्र तत्र विचरन्ति स्म, तान् निर्भय स्वतन्त्ररूपेण दृष्ट्वा मम मनसि महान् सन्तोषः आगतः वर्तते। तस्मिन् समये एतान् सर्वान् दृश्यान् दृष्ट्वा मम अतीव प्रसन्नता अभवत्। पश्यन्तु भो, अत्र वर्तन्ते एव अरण्यानि इति। पुनः एकः वर्तते, किमिति चेत् प्रकृत्या प्राप्त संपद विषय अनुभवः। जगति सामान्यरूपेण वयं पश्यामः चेत् यत् ये जनाः अधिकं शैत्यम् अनुभवन्ति, ते प्रकृत्या प्राप्त आतपे गत्वा शीघ्रमेव सुखम् अनुभवन्ति। यदा अधिकम् आतपं वर्तते तदा किं कुर्वन्ति जनाः, तत्र वृक्षाणां समीपे गत्वा नाम तेषाम् अधः तिष्ठन्ति, तत्र गत्वा ते शैत्यम् अनुभवन्ति। एवं ये बुभुक्षाम् अनुभवन्ति ते वृक्षस्य समीपे गत्वा फलं प्राप्नुवन्ति। पुनः एवमेव वयं प्राकृतिकानां सम्पदानाम् उपयोगं कुर्मः। अतः वक्तुं शक्यते यत् प्रकृतिः अस्माकं कृते चिर सुखं प्रददाति इति। पश्यन्तु अत्र, पुनः यदा प्रकृतेः समीपं गत्वा मम चिन्तनं किम् आसीत्, पश्यन्तु अत्र एका महोदया किं कुर्वन्ती अस्ति। एका महोदया अत्र चिन्तनं कुर्वन्ति, चिन्तां वा कुर्वन्ति इति। तर्हि भविष्यविषये चिन्तां कुर्वन्ति अस्ति इति। पश्यतु, जगति स्थितजीवानां विषये अस्मिन् संसारे ये जनाः सन्ति, जीवा निवसन्ति वा, ते सर्वे सुखमेव वाञ्छन्ति। पुनः दुःखतः भयभीतः अपि भवन्ति। तेषां सर्वेषां जीवानां एषा सामान्यः स्थितिः वर्तते, दृश्यते। लोके स्थिताः जीवाः यदा दुःखम् अनुभवन्ति तदा ते दुःखानां परिहर्तुम् उपायं चिन्तयति। तेषां दुःखानां परिहर्तुम् उपायः प्रकृतौ एव वर्तन्ते। पश्यन्तु भो, अहो परीक्षायाः विषये एषा महोदया किमिति चिन्तनं कुर्वन्ती अस्ति। यदा जीवा प्रकृतेः समीपे गत्वा ध्यानं, योगं, जपं च कुर्वन्ति तदा ते स्वाभाविकरूपेण सुखम् अनुभवन्ति। प्रकृतिः सर्वेषां कृते वायुं, जलं, भोजनं, औषधिः, वस्त्रम्, आवासं च इत्यादिकं दत्त्वा प्राणानां रक्षति, नास्ति अत्र संशयः। अतः अस्माकं जीवने प्रकृतेः महान् उपकारम् अस्ति एव। पुनः प्रकृतेः विषये किमिति, प्रकृतेः विषये स्वतन्त्रचिन्तनं, किं प्रकृतिः अस्माकम् उपरि सदैव उपकरोति इति। अतः अस्याः विषये मम मनसि केचन प्रश्नोत्तराणि चिन्तने एव आगताः सन्ति। यथा एतया प्रकृत्या माध्यमेन किमिति अस्माकं कृते सर्वं सुलभतायाः प्रदत्तमस्ति। अतः अस्याः प्रकृतेः कर्ता कः वर्तते, नाम कर्ता कः अस्ति इति विषये चेत् वयं पश्यामः तर्हि पश्यन्तु अत्र अस्याः प्रकृत्या नाम कर्ता कोऽपि न दृश्यते। नाम ये केऽपि जनाः सन्ति ते नाम सनातना एव प्रकृतिः अस्ति इति। पुनः अन्ये जनाः चिन्तनं कुर्वन्ति ईश्वरः अपि अस्याः प्रकृत्याः नाम किं कर्ता अस्ति इति। पुनः प्रकृति अस्माकं कृते किं सन्देशं ददाति, प्रकृति अस्माकं कृते एवं पश्यतु अत्र, पश्यन्तु किं सन्देशं ददाति चेत् सदैव किं कर्तव्यं, प्रकृति महान् तत्त्वं वर्तते। अतः परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकार्थम् इदं शरीरम्। अतः प्रकृति अस्माकं कृते सन्देशं ददाति सदैव परोपकारः कर्तव्यः इति। पश्यन्तु अत्र एते महोदयाः किं कुर्वन्ति सन्ति,
डोनेट् कुर्वन्ति। पश्यन्तु पुनः, यदा अहं तत्र गतवान्, नाम साक्षात् वृक्षाणां समीपे गतवान्, तत्र अधः उपविष्टवान्, तदा मम मनसि का संकल्पना आगता अस्ति इति चेत्, संकल्पना अस्माभिः अस्याः स्वाभाविकप्रकृत्याः सह दुर्व्यवहारः न करणीया, दुर्व्यवहारः कदापि न करणीया। तथा च वृक्षाणां वनस्पतीनां च कर्तनं कदापि न कर्तव्यः। चेत वयं वनस्पतीनां वृक्षाणां कर्तनं करिष्यामः तर्हि अग्रिमसमये अस्माकं कृते एव हानिः वर्तते। अतः अस्माकं कृते किमपि प्राप्तं न भविष्यति। अतः किं करोमि? खण्डनं न करोमि, कर्तनं न करोमि, भञ्जनं न करोमि चेत् सर्वे जनाः एषः नियमः चेत् स्वीकुर्वन्ति, तर्हि ते अग्रे गत्वा सुखम् अनुभवन्ति। यतोहि प्रकृति अस्मान् जीवितुम् अनेकानि साधनानि प्रयच्छति, यथा भोक्तुं भोजनं। वदन्तु वो, भोक्तुं भोजनम् अस्माकं कृते कुतः लभ्यते इति चेत् प्रकृत्या एव लभ्यते खलु। अतः भोक्तुं भोजनं प्रकृति ददाति, पातुं जलं ददाति, जीवितुं वायुः ददाति, पक्वम् अग्निः ददाति इत्यादिना सा अस्मभ्यम् उपकरोति। अतः प्रकृत्या सह दुर्व्यवहारः कदापि न करणीयः इति मम मनसि संकल्पना आगता वर्तते। सेव अर्थ इति। पश्यन्तु, अत्र एका महोदया सुरक्षां करोति इति सन्देशमपि ददाति। एवं कृत्वा अग्रे किं भविष्यति? मम मनसि एकः आगतः वर्तते, किमिति, प्रकृत्या सह शिक्षणं। चेत् छात्राणां बालानां प्रकृत्या सह शिक्षणं भविष्यति, तदा छात्राः एतेषां विषयाणाम् उपरि चिन्तनं स्वयमेव करिष्यन्ति। नाम समाजे स्थितानां जीवानां प्रति किमिति, नैतिकतां कर्तव्यमिति स्वाभाविक एव मनसि तत्र गत्वा आगमिष्यति। नाम नैतिकशिक्षां प्राप्नुवन्ति। नैतिकशिक्षामिति दानं कर्तव्यं, नाम परोपकारः कर्तव्यः, पुनः परस्परं स्नेहरूपेण किमिति वासं कर्तव्यम्। अतः नैतिकशिक्षां ते छात्राः प्राप्नुवन्ति, अत्र संशयः नास्ति। पुनः पादपेषु अपि आत्मा भवति इति विषये ते ज्ञास्यन्ति। चेत् तेषां कृते पुनः पुनः वारं वारं वदामि, तर्हि ते छात्राः ज्ञास्यन्ति अत्र पादपेषु जीवनं भवति, अतः ते पादपानां खण्डनं न करिष्यन्ति, नाम न कुर्वन्ति। चेत् पादपेषु वृक्षाणां पादपानां वृक्षाणां चेत् खण्डनं न कुर्वन्ति, तर्हि अग्रिम समये अस्माकं कृते एव लाभः साक्षात् दृश्यते। पश्यतु पुनः किं पाठनीयं तदा? ईश्वरविषये, ईश्वरसृष्टिविषये च आध्यात्मिकज्ञानं। चेत् प्रकृत्या सह शिक्षणं भविष्यति, तदा ते छात्राः स्वयमेव ईश्वरविषये ज्ञास्यन्ति। अस्य संसारस्य कर्ता कः अस्ति? ईश्वरः कः अस्ति? ईश्वरसविधे नाम कः शक्त्यः वर्तन्ते, तान् सर्वान् विषयान् ते छात्राः स्वयमेव अवगच्छन्ति। नास्ति अत्र संशयः इति। नाम ईश्वरविषये, ईश्वरसृष्टिविषये च आध्यात्मिकं ज्ञानं। पुनः स्वस्य शरीरस्य कृते मानसिकरूपेण स्वास्थ्यं भवितुं ते छात्राः योगादिशिक्षणस्य अभ्यासेन सर्वाङ्गीण विकास विषये चिन्तयन्ति। पश्यन्तु, अत्र एका महोदया योगम कुर्वन्ती अस्ति। नाम अष्टांग योगा के फायदे, हर रोज करने से शरीर के सभी अंग, चेस्ट, पीठ, कंधे, हाथ आदि मजबूत होते हैं। सुखासन मुद्रा में यह महोदया बैठी हुई है और बैठ करके योग को कर रही है। अतः छात्र यदि इस प्रकार से प्रकृति के साथ में अध्ययन करेंगे तो वो इन सब विषयों के बारे में जानेंगे और स्वस्थ होंगे। यहाँ पर कोई संदेह नहीं है। दिमाग तेज होता है और आदमी की उम्र भी बढ़ती है। नाम मानसिक स्थिति समीचीना भविष्यति। पुनः अष्टांग योग के अभ्यास से शरीर को लचीला बनाया जाता है। पीठ और गर्दन में मौजूद दर्द कम होता है। मोटापा आसानी से कम किया जाता है। इस प्रकार की शिक्षा
कहाँ से प्राप्त होगी? प्रकृति के साथ में अध्ययन करने से ही प्राप्त होगी। भवन्ता सर्वे ध्यानेन श्रुतवन्ता ध्यानेन दृष्टवन्ता अतः भवतां सर्वेषां कृते पुनः पुनः धन्यवादं ज्ञापयामि प्रकटं करोमि इति। धन्यवादः सर्वेषां कृते।